श्री गुरुभ्यो नमः हरिः ॐ अथ दुर्गा सूक्तम् ॐ जातवेदशासनवामसोममराति यतो निदहति वेदाः स नः पर्षति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः ताम् अग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु दुष्टाम् दुर्गाम् देवीम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारय नद्यो अस्मान् स्वस्ति विदति दुर्गाणि विश्वा भूश्च पृथिवे बहुला न भूर्वे भवातो कायतनयाय संयो विश्वानिनो दुर्गः जातवेदः सन्दुम् न नावादुरिताति परशे अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् भोद्यविता तनूना प्रथनाचितकम् सहमानमुग्रमग्निघम् भुवे अमृतमासदस्तात् स नः पर्षति दुर्गाणि विश्वाक्षामग्देवो अतिदुरितात्यग्निः प्रत्नोषि कमेढ्यो अध्वरेषु सनाच्छवोतानव्यश्च सत्से स्वाञ्चा आज्ञेदनुवम् विप्रयस्वास्मभ्यम् च सौभगमायुजस्वा गोभिरजुष्टमयुजोऽनुषिक्तम् तवेन्द्रविष्णोरनुसञ्चरेम नाकश्च पृष्टममि संवसानो वैष्णवीम् लोक इयमादयन्ता कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्।